హలో ఫ్రెండ్స్, ఫిబ్రవరి 4, 2025 మన తిరుమలలో జరిగిన రథసప్తమిని కల్లారా చూసి ఆనందించండి. ఇక్కడ 8 వాహనాలు మనకి కనిపిస్తాయి. ఫస్ట్ నేను లాస్ట్ వరకు అన్ని వాహనాల పేర్లు చెప్తాను. మీరు కూడా వీడియోలో లాస్ట్ వరకు స్కిప్ చేయకుండా చూసి మన స్వామివారి ఆశీర్వాదాన్ని పొందండి. మొదటి వాహనం సూర్యప్రభ వాహనం, రెండవ వాహనం చిన్నశేష వాహనం, మూడవ వాహనం హనుమంత వాహనం, నాలుగవ వాహనం గరుడ వాహనం, ఐదవ వాహనం చక్ర వాహనం, ఆరవ వాహనం కల్పవృక్ష వాహనం, ఏడవ వాహనం సర్వభూపాల వాహనం, ఎనిమిదవ వాహనం చంద్రప్రభ వాహనం. వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూసి మన స్వామివారి దర్శనాన్ని పొందండి. గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద. భృగుముని పూజిత గోవింద భూమి యజ్ఞ ఫల గోవింద వికుంఠ విరక్త గోవింద వెంకటగిరిహిత గోవింద వల్మీక శుద్ధ గోవింద గోక్షీర తృప్త గోవింద గోపాల ఘటిత గోవింద బహుళావర్ధిత గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద. మృగయా వినోద గోవింద మద గజ మద హర గోవింద పద్మా ప్రేమిక గోవింద పరిణయోత్సుక గోవింద కుబేర కృపాత్ర గోవింద గురుతర రుణయుత గోవింద కళ్యాణప్రియ గోవింద కళ్యాణ ప్రియ గోవింద కలియుగర సమయ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద. శ్రీశైలేశ గోవింద శేషశైలేశ గోవింద శ్రీశైలేశ గోవింద శేషశైలేశ గోవింద శ్రీ గరుడ నిలయ గోవింద శ్రీ వెంకటవర గోవింద. నారాయణాద్రి గోవింద వృషభాధీశ గోవింద వృషపర్వతేశ గోవింద సప్తశైలేశ గోవింద. సుప్రభాతరస గోవింద విశ్వరూప విభు గోవింద రోమాల రుచిర గోవింద నిత్య కళ్యాణ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద గిరి గోవింద శ్రీ వెంకటేశ గోవింద. గోవింద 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 గోవింద. రథసప్తమి రథ గోవింద తెప్పోత్సవహిత గోవింద పారువేట పటు గోవింద ప్రణయ కలహ షటు గోవింద. పుష్పయాగయుగ గోవింద పుణ్య ప్రపూర్ణ గోవింద. గోవింద, ఊహాతీత గోవింద. సేవా ప్రియ గోవింద, భవ భయ భంజన గోవింద, బ్రహ్మాది సేవిత గోవింద, బ్రహ్మోత్సవ నవ గోవింద. గోవింద హరి గోవింద, గోకుల నందన గోవింద, గోవింద గిరి గోవింద, శ్రీ వెంకటేశ గోవింద, గోవింద హరి గోవింద, గోకుల నందన గోవింద, గోవింద గిరి గోవింద, శ్రీ వెంకటేశ గోవింద. వెంకటేశ శ్రీనివాస శేషశైలవాస మాధవ కేశవ మధుసూదన, మాధవ కేశవ మధుసూదన, నందనందన నరహరి నారాయణ, పరమాత్మ పరంధామ పరమానంద, అచ్యుత అనంత గోవింద, అచ్యుత అనంత గోవింద. వేయి నామాల వాడ వెంకటేశుడా, మూడు నామాల ముద్దు శ్రీనివాసుడా. వేయి నామాల వాడ వెంకటేశుడా, మూడు నామాల ముద్దు శ్రీనివాసుడా. కోటి కోటి దండాలయ్యా కోనేటి రాయడా, కోటి కోటి దండాలయ్యా కోనేటి రాయడా, కోరుకున్న వారి కొంగు బంగారు దేవుడా. సర్వేశ్వర పరమేశ్వర శాంతాకారా, శంఖ చక్రధరా సప్తశైలేశ్వరా. సుప్రభాత సేవలో సూర్యుడవయ్యా, సూర్యుడవయ్యా, అజ్ఞానపు చీకటులను అణచెదవయ్యా. మాధవ కేశవ అభిషేక సేవలో మురిసేవయ్యా, మురిసేవయ్యా, ఆత్మ కల్మషముల కడిగి కాచేవయ్యా. శ్రీకరా శ్రీధరా, కోటి కోటి దండాలయ్యా కోనేటి రాయడా, కోరుకున్న వారి కొంగు బంగారు దేవుడా. పద్మనాభ హృషికేశ, పద్మనాభ హృషికేశ పన్నగ శయన, పరశురామ బలరామ రఘుకుల రామ, పురుషోత్తమ పుణ్య పురుష పుండరీకాక్ష, వామన వాసుదేవ వాంఛిత వరద. వేయి నామాల వాడ వెంకటేశుడా, మూడు నామాల ముద్దు శ్రీనివాసుడా. నిజ పాద దర్శనమున నిలిచేవయ్యా, నిలిచేవయ్యా, నీ పాదాలే దిక్కు అని చాటెదవయ్యా. అచ్యుత. కొలిచినవారి కొంగు బంగారమైనవాడు, తలచినవారి తలవాకిట నిలిచి కాచేవాడు, ముల్లోకాలకు మూలమై 1000 నామాలతో విరాజిల్లేవాడు శ్రీ వెంకటేశ్వరుడు. ఆ వెంకటేశుని 1000 నామాలను శ్రీ వెంకటేశ్వర సహస్రనామాలుగా సుస్వర సహితంగా భక్తలోకానికి అందిస్తున్నాం. వీనుల విందైన ఆ శ్రీనివాసుని సహస్రనామాలను విని తరించండి. ఓం శ్రీ వెంకటేశాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం విశ్వేశాయ నమః. ఓం విశ్వభావనాయ నమః. ఓం విశ్వసృజే నమః. ఓం విశ్వసంహర్త్రే నమః. ఓం విశ్వప్రాణాయ నమః. ఓం విరాడ్వపుషే నమః. ఓం శేషాద్రినిలయాయ నమః. ఓం అశేషభక్తదుఃఖప్రణాశనాయ నమః. ఓం శేషస్తుత్యాయ నమః. ఓం శేషసాయినే నమః. ఓం విశేషజ్ఞాయ నమః. ఓం విభవే నమః. ఓం స్వభువే నమః. ఓం విష్ణవే నమః. ఓం జిష్ణవే నమః. ఓం వర్ధిష్ణవే నమః. ఓం ఉత్సహిష్ణవే నమః. ఓం సహిష్ణుకాయ నమః. ఓం భ్రాజిష్ణవే నమః. ఓం గ్రసిష్ణవే నమః. ఓం వర్తిష్ణవే నమః. ఓం భరిష్ణుకాయ నమః. ఓం కాలయంత్రే నమః. ఓం కాలగోప్త్రే నమః. ఓం కాలాయ నమః. ఓం కాలాంతకాయ నమః. ఓం అఖిలాయ నమః. ఓం కాలగమ్యాయ నమః. ఓం కాలకంఠవంధ్యాయ నమః. ఓం కాలకలేశ్వరాయ నమః. ఓం శంభవే నమః. ఓం స్వయంభువే నమః. ఓం అంభోజనాభాయ నమః. ఓం స్తంభితవారిధయే నమః. ఓం అంబోధినందినీజానయే నమః. ఓం శోణాంభోజపదప్రభాయ నమః. ఓం కంబుగ్రీవాయ నమః. ఓం శంబరారిరూపాయ నమః. ఓం శంబరచేక్షణాయ నమః. ఓం బింబాధరాయ నమః. ఓం బింబరూపిణే నమః. ఓం ప్రతిబింబక్రియాతిగాయ నమః. ఓం గుణవతే నమః. ఓం గుణగమ్యాయ నమః. ఓం గుణాతీతాయ నమః. ఓం గుణప్రియాయ నమః. ఓం దుర్గుణధ్వంసకృతే నమః. ఓం సర్వసుగుణాయ నమః. ఓం గుణభాసకాయ నమః. ఓం పరేశాయ నమః. ఓం పరమాత్మనే నమః. ఓం పరస్మై జ్యోతిషే నమః. ఓం పరాయైకతయే నమః. ఓం పరస్మై పదాయ నమః. ఓం వియద్వాసనే నమః. ఓం పారంపర్య శుభప్రదాయ నమః. ఓం బ్రహ్మాండగర్భాయ నమః. ఓం బ్రహ్మణ్యాయ నమః. ఓం బ్రహ్మసృజే నమః. ఓం బ్రహ్మబోధితాయ నమః. ఓం బ్రహ్మస్తుత్యాయ నమః. ఓం బ్రహ్మవాదినే నమః. ఓం బ్రహ్మచర్య పరాయణాయ నమః. ఓం సత్యవ్రతార్థ సంతుష్టాయ నమః. ఓం సత్యరూపిణే నమః. ఓం వృషాంగవతే నమః. ఓం సోమకప్రాణహారిణే నమః. ఓం ఆనీతాంనాయాయ నమః. ఓం అబ్ధిసంచరాయ నమః. ఓం దేవాసురవరస్తుత్యాయ నమః. ఓం పతన్మందరధారకాయ నమః. ఓం ధన్వంతరయే నమః. ఓం కచ్చపాంగాయ నమః. ఓం పయోనిధి విమంథకాయ నమః. ఓం అమరామృత సంధాత్రే నమః. ఓం ధృత సమ్మోహినీ వపుషే నమః. ఓం హరమోహక మాయావినే నమః. ఓం రక్షస్సందోహ భంజనాయ నమః. ఓం హిరణ్యాక్ష విదారిణే నమః. ఓం యజ్ఞాయ నమః. ఓం యజ్ఞ విభావనాయ నమః. ఓం యజ్ఞీయోర్వి సముద్ధర్త్రే నమః. ఓం లీలాక్రోడాయ నమః. ఓం ప్రతాపవతే నమః. ఓం దండకాసుర విధ్వంసినే నమః. ఓం వక్రదంష్ట్రాయ నమః. ఓం క్షమాధరాయ నమః. ఓం గంధర్వశాపహరణాయ నమః. ఓం పుణ్యగంధాయ నమః. ఓం విచక్షణాయ నమః. ఓం కరాళవక్త్రాయ నమః. ఓం సోమార్కనేత్రాయ నమః. ఓం షడ్గుణవైభవాయ నమః. ఓం శ్వేతఘోణినే నమః. ఓం ఘూర్ణితభ్రువే నమః. ఓం ఘుర్ఘురధ్వని విభ్రమాయ నమః. ఓం ద్రాఘీయసే నమః. ఓం నీలకేశినే నమః. ఓం జాగ్రదంబులోచనాయ నమః. ఓం గృణావతే నమః. ఓం ఘృణిసమ్మోహాయ నమః. ఓం మహాకాలాగ్నిదీధితయే నమః. ఓం జ్వాలాకరాళవదనాయ నమః. ॐ महोल्काकुलवीक्षणाय नमः। ॐ सटानिर्भिन्नमेघौघाय नमः। ॐ दंष्ट्रारुव्याप्तदिक्तटाय नमः। ॐ उच्छ्वासाकृष्टभूतेशाय नमः। ॐ निःश्वासत्यक्तविश्वसृजे नमः। ॐ अन्तर्भ्रमज्जगद्गर्भाय नमः। ॐ अनन्ताय नमः। ॐ ब्रह्मकपालहृते नमः। ॐ उग्राय नमः। ॐ वीराय नमः। ॐ महाविष्णवे नमः। ॐ ज्वलनाय नमः। ॐ सर्वतोमुखाय नमः। ॐ नृसिंहाय नमः। ॐ भीषणाय नमः। ॐ भद्राय नमः। ॐ मृत्युमृत्यवे नमः। ॐ सनातनाय नमः। ॐ सभास्तम्भोद्भवाय नमः। ॐ भीमाय नमः। ॐ शिरोमालिने नमः। ॐ महेश्वराय नमः। ॐ द्वादशादित्यचूडालाय नमः। ॐ कल्पधूमसटाक्षवये नमः। ॐ हिरण्यकोरस्थुलभिन्नकाय नमः। ॐ सिंहमुखाय नमः। ॐ अनघाय नमः। ॐ प्रह्लादवरदाय नमः। ॐ धीमते नमः। ॐ भक्तसङ्घप्रतिष्ठिताय नमः। ॐ ब्रह्मरुद्रादिसंसेव्याय नमः। ॐ सिद्धसाध्यप्रपूजिताय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ देवेशाय नमः। ॐ ज्वालाजिह्वान्त्रमालिकाय नमः। ॐ खड्गिने नमः। ॐ खेटिने नमः। ॐ महेश्वासिने नमः। ॐ कपालिने नमः। ॐ मुसलिने नमः। ॐ हलिने नमः। ॐ पासिने नमः। ॐ शूलिने नमः। ॐ महाबाहवे नमः। ॐ ज्वरघ्नाय नमः। ॐ रोगलुण्ठकाय नमः। ॐ मौञ्जीयुजे नमः। ॐ छात्रकाय नमः। ॐ दण्डिने नमः। ॐ कृष्णाजिनधराय नमः। ॐ वटवे नमः। ॐ अधीतवेदाय नमः। ॐ वेदान्तोद्धारकाय नमः। ॐ ब्रह्मनैष्ठिकाय नमः। ॐ अहीनशयनप्रीताय नमः। ॐ आदितेयाय नमः। ॐ अनघाय नमः। ॐ हरये नमः। ॐ संवित्प्रियाय नमः। ॐ सामवेद्याय नमः। ॐ बलिवेस्म प्रतिष्ठिताय नमः। ॐ बलिक्षालितपादाब्जाय नमः। ॐ विन्ध्यावलिविमानिताय नमः। ॐ त्रिपादभूमिस्वीकर्त्रे नमः। ॐ विश्वरूपप्रदर्शकाय नमः। ॐ धृतत्रिविक्रमाय नमः। ॐ स्वाङ्घ्रिनखभिन्नाण्डखर्पराय नमः। ॐ पज्जातवाहिनीधारा पवित्रितजगत्त्रयाय नमः। ॐ विधिसम्मानिताय नमः। ॐ पुण्याय नमः। ॐ दैत्ययोध्रे नमः। ॐ जयोर्जिताय नमः। ॐ सुरराज्यप्रदाय नमः। ॐ शुक्रमदहृते नमः। ॐ सुगतीश्वराय नमः। ॐ जामदग्न्याय नमः। ॐ कुठारिणे नमः। ॐ कार्तवीर्यविदारणाय नमः। ॐ रेणुकाया शिरोहारिणे नमः। ॐ दुष्टक्षत्रियमर्दनाय नमः। ॐ वर्चस्विने नमः। ॐ दानशीलाय नमः। ॐ धनुष्मते नमः। ॐ ब्रह्मवित्तमाय नमः। ॐ अत्युदग्राय नमः। ॐ समग्राय नमः। ॐ न्यग्रोधाय नमः। ॐ दुष्टनिग्रहाय नमः। ॐ रविवंशसमुद्भूताय नमः। ॐ राघवाय नमः। ॐ भरताग्रजाय नमः। ॐ कौसल्यातनयाय नमः। ॐ रामाय नमः। ॐ विश्वामित्रप्रियङ्कराय नमः। ॐ ताटकारये नमः। ॐ सुबाहुघ्नाय नमः। ॐ बलातिबलमन्त्रवते नमः। ॐ अहल्याशापविच्छेदिने नमः। ॐ प्रविष्टजनकालयाय नमः। ॐ स्वयंवरसभासंस्थाय नमः। ॐ ईशचापप्रभञ्जनाय नमः। ॐ जानकीपरिणेत्रे नमः। ॐ जनकाधीशसंस्तुताय नमः। ॐ जमदग्नितनूजातयोद्रे नमः। ॐ अयोध्याधिपाग्रण्ये नमः। ॐ पितृवाक्यप्रतीपालाय नमः। ॐ त्यक्तराज्याय नमः। ॐ सलक्ष्मणाय नमः। ॐ ससीताय नमः। ॐ चित्रकूटस्थाय नमः। ॐ भरताहितराज्यकाय नमः। ॐ काकदर्पप्रहर्त्रे नमः। ॐ दण्डकारण्यवासकाय नमः। ॐ पञ्चवटीविहारिणे नमः। ॐ स्वधर्मपरिपोषकाय नमः। ॐ विरादघ्ने नमः। ॐ अगस्त्यमुख्यमुनिसम्मानिताय नमः। ॐ पुंसे नमः। ॐ इन्द्रचापधराय नमः। ॐ खड्गधराय नमः। ॐ अक्षयसायकाय नमः। ॐ खरान्तकाय नमः। ॐ दूषणारये नमः। ॐ ॐ त्रिशिरस्करिपवे नमः। ॐ वृषाय नमः। ॐ शूर्पणखानासाच्छेत्रे नमः। ॐ वल्कलधारकाय नमः। ॐ जटावते नमः। ॐ पर्णशालास्थाय नमः। ॐ मारीच बलमर्दकाय नमः। ॐ पक्षिराट्कृतसंवादाय नमः। ॐ रवितेजसे नमः। ॐ महाबलाय नमः। ॐ शबर्यानीतफलभुजे नमः। ॐ हनूमत्परितोषिताय नमः। ॐ सुग्रीवाभयदाय नमः। ॐ दैत्यकायक्षेपणभासुराय नमः। ॐ सप्तसालसमुच्छेत्रे नमः। ॐ बालिहृते नमः। ॐ कपिसंवृताय नमः। ॐ वायुसूनुकृतासेवाय नमः। ॐ त्यक्तपम्पाय नमः। ॐ कुशासनाय नमः। ॐ उदन्वत्तीरगाय नमः। ॐ सूराय नमः। ॐ विभीषणवरप्रदाय नमः। ॐ सेतुकृते नमः। ॐ दैत्यघ्ने नमः। ॐ प्राप्तलङ्काय नमः। ॐ अलङ्कारवते नमः। ॐ अधिकाय शिरश्छेत्रे नमः। ॐ कुम्भकर्णविभेदनाय नमः। ॐ दशकण्ठशिरोध्वंसिने नमः। ॐ जाम्बवत्प्रमुखावृताय नमः। ॐ जानकीसाय नमः। ॐ सुराध्यक्षाय नमः। ॐ साकेतेशाय नमः। ॐ पुरातनाय नमः। ॐ पुण्यश्लोकाय नमः। ॐ वेदवेद्याय नमः। ॐ स्वामितीर्थनिवासकाय नमः। ॐ लक्ष्मीसरः केळिलोलाय नमः। ॐ लक्ष्मीसाय नमः। ॐ लोकरक्षकाय नमः। ॐ देवकीगर्भसम्भूताय नमः। ॐ यशोदेक्षणलालिताय नमः। ॐ वसुदेवकृतस्तोत्राय नमः। ॐ नन्दगोपमनोहराय नमः। ॐ चतुर्भुजाय नमः। ॐ कोमलाङ्गाय नमः। ॐ गदावते नमः। ॐ नीलकुन्तलाय नमः। ॐ पूतनाप्राणसंहर्त्रे नमः। ॐ तृणावर्तविनाशनाय नमः। ॐ गर्गारोपितनामाङ्काय नमः। ॐ वासुदेवाय नमः। ॐ अधोक्षजाय नमः। ॐ गोपिकास्तन्यपायिने नमः। ॐ बलभद्रानुजाय नमः। ॐ अच्युताय नमः। ॐ वयाघ्रनखभूषाय नमः। ॐ वत्सजिते नमः। ॐ वत्सवर्धनाय नमः। ॐ क्षीरसारासनरताय नमः। ॐ दधिभाण्डप्रमर्दनाय नमः। ॐ नवनीतापहर्त्रे नमः। ॐ नीलनीरदभासुराय नमः। ॐ आभीरदृष्टदौर्जन्याय नमः। ॐ नीलपद्मनिभाननाय नमः। ॐ मातृदर्शितविश्वास्याय नमः। ॐ उलूखलनिबन्धनाय नमः। ॐ नलकूबरशापान्ताय नमः। ॐ गोधूलिच्छुरिताङ्गकाय नमः। ॐ गोसङ्घरक्षकाय नमः। ॐ श्रीसाय नमः। ॐ बृन्दारण्यनिवासकाय नमः। ॐ वत्सान्तकाय नमः। ॐ बकद्वेषिणे नमः। ॐ दैत्याम्बुदमहानिलयाय नमः। ॐ महाजगरचण्डाग्नये नमः। ॐ शकटप्राणकण्टकाय नमः। ॐ इन्द्रसेव्याय नमः। ॐ पुण्यगात्राय नमः। ॐ खरजिते नमः। ॐ चण्डदीधितये नमः। ॐ ताळपक्वफलासिने नमः। ॐ काळीयफणिदर्पघ्ने नमः। ॐ नागपत्नीस्तुतिप्रीताय नमः। ॐ प्रलम्बासुरखण्डनाय नमः। ॐ दावाग्निबलहारिणे नमः। ॐ फलाहारिणे नमः। ॐ गदाग्रजाय नमः। ॐ गोपाङ्गनाचेलचोराय नमः। ॐ पाथोलीलाविशारदाय नमः। ॐ वंशगानप्रवीणाय नमः। ॐ गोपीहस्ताम्बुजार्चिताय नमः। ॐ मुनिपत्याहृताहाराय नमः। ॐ मुनिश्रेष्ठाय नमः। ॐ मुनिप्रियाय नमः। ॐ गोवर्धनाद्रिसन्धर्त्रे नमः। ॐ सङ्क्रन्दनतमोपहाय नमः। ॐ सदुद्यानविलासिने नमः। ॐ रासक्रीडापरायणाय नमः। ॐ वरुणाभ्यर्चिताय नमः। ॐ गोपीप्रार्थिताय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अक्रूरस्तुतिसम्प्रीताय नमः। ॐ कुब्जायौवनदायकाय नमः। ॐ मुष्टिकोरः प्रहारिणे नमः। ॐ चाणूरोदरधारणाय नमः। ॐ मल्लयुद्धाग्रगण्याय नमः। ॐ पितृबन्धनमोचकाय नमः। ॐ मत्तमातङ्गपञ्चास्याय नमः। ॐ कंसग्रीवानिकृन्दनाय नमः। ॐ उग्रसेन प्रतिष्ठात्रे नमः। ॐ रत्नसिंहासनस्थिताय नमः। ॐ कालनेमिखलद्वेषिणे नमः। ॐ मुचुकुन्दवरप्रदाय नमः। ॐ साल्वसेवितदुर्दर्शराजस्मय निवारणाय नमः। ॐ रुक्मिगर्वापहारिणे नमः। ॐ रुक्मिणीनयनोत्सवाय नमः। ॐ प्रद्युम्नजनकाय नमः। ॐ कामिने नमः। ॐ प्रद्युम्नाय नमः। ॐ द्वारकाधिपाय नमः। ॐ मन्याहर्त्रे नमः। ॐ महामायाय नमः। ॐ जाम्बवत्कृतसङ्गराय नमः। ॐ जाम्बूनदाम्बरधराय नमः। ॐ गम्याय नमः। ॐ जाम्बवती विभवे नमः। ॐ काळिन्दी प्रथितारामकेळये नमः। ॐ गुञ्जावतंसकाय नमः। ॐ मन्दारसुमनोभास्वते नमः। ॐ शचीसाभीष्टदायकाय नमः। ॐ सत्राजिन्मानसोल्लासिने नमः। ॐ सत्याजानये नमः। ॐ सुभावहाय नमः। ॐ शतधन्वहराय नमः। ॐ सिद्धाय नमः। ॐ पाण्डवप्रियकोत्सवाय नमः। ॐ भद्रप्रियाय नमः। ॐ सुभद्राय भ्रात्रे नमः। ॐ नागजिती विभवे नमः। ॐ किरीटकुण्डलधराय नमः। ॐ कल्पपल्लवलालिताय नमः। ॐ भैष्मीप्रणयभाषावते नमः। ॐ मित्रविन्दाधिपाय नमः। ॐ अभयाय नमः। ॐ स्वमूर्तिकेळि सम्प्रीताय नमः। ॐ लक्ष्मणोदारमानसाय नमः। ॐ प्राग्ज्योतिषाधिपध्वंसिने नमः। ॐ तत्सैन्यान्तकराय नमः। ॐ अमृताय नमः। ॐ भूमिस्तुताय नमः। ॐ भूरिभोगाय नमः। ॐ भूषणाम्बरसंयुताय नमः। ॐ बहुरामाकृताह्लादाय नमः। ॐ गन्धमाल्यानुलेपनाय नमः। ॐ नारदादृष्टचरिताय नमः। ॐ देवेशाय नमः। ॐ विश्वराजे नमः। ॐ गुरवे नमः। ॐ बाणबाहुविदारकाय नमः। ॐ तापज्वरविनाशकाय नमः। ॐ उषोद्धर्षयित्रे नमः। ॐ अव्यक्ताय नमः। ॐ शिववाक्तुष्टमानसाय नमः। ॐ महेशज्वरसंस्तुत्याय नमः। ॐ शीतज्वरभयान्तकाय नमः। ॐ मृगराजोद्धारकाय नमः। ॐ पौण्ड्रकादिवधोद्यताय नमः। ॐ विविधारिचलोद्विग्नब्राह्मणेषु दयापराय नमः। ॐ जरासन्धबलद्वेषिणे नमः। ॐ केशिदैत्यभयङ्कराय नमः। ॐ चक्रिणे नमः। ॐ चैद्यान्तकाय नमः। ॐ सभ्याय नमः। ॐ राजबन्धविमोचकाय नमः। ॐ राजसूय हविर्भोक्त्रे नमः। ॐ स्निग्धाङ्गाय नमः। ॐ शुभलक्षणाय नमः। ॐ धानाभक्षणसम्प्रीताय नमः। ॐ कुचेलाभीष्टदायकाय नमः। ॐ सत्त्वादिगुणगम्भीराय नमः। ॐ द्रौपदी मानरक्षकाय नमः। ॐ भीष्मध्येयाय नमः। ॐ भक्तवत्स्याय नमः। ॐ भीमपूजाय नमः। ॐ दयानिधये नमः। ॐ दन्तवक्त्रशिरश्चेत्रे नमः। ॐ कृष्णाय नमः। ॐ कृष्णसखाय नमः। ॐ स्वराजे नमः। ॐ वैजयन्ती प्रमोदिने नमः। ॐ बर्हिबर्ह विभूषणाय नमः। ॐ पार्थकौरवसन्धानकारिणे नमः। ॐ दुःशासनान्तकाय नमः। ॐ बुद्धाय नमः। ॐ विशुद्धाय नमः। ॐ सर्वज्ञाय नमः। ॐ क्रतुहिंसा विनिन्दकाय नमः। ॐ त्रिपुरस्त्रीमानभङ्गाय नमः। ॐ सर्वशास्त्रविशारदाय नमः। ॐ निर्विकाराय नमः। ॐ निर्ममाय नमः। ॐ निराभासाय नमः। ॐ निरामयाय नमः। ॐ जगन्मोहकधर्मिणे नमः। ॐ दिग्वस्त्राय नमः। ॐ दिक्पतीश्वराय नमः। ॐ कल्किने नमः। ॐ म्लेच्छप्रहर्त्रे नमः। ॐ दुष्टनिग्रहकारकाय नमः। ॐ धर्मप्रतिष्ठाकारिणे नमः। ॐ चातुर्वर्ण्यविभागकृते नमः। ॐ युगान्तकाय नमः। ॐ युगाक्रान्ताय नमः। ॐ युगकृते नमः। ॐ युगभासकाय नमः। ॐ कामानये नमः। ॐ कामकारिणे नमः। ॐ निष्कामाय नमः। ॐ कामितार्थदाय नमः। ॐ सवितुर्वरेण्याय भर्गसे नमः। ॐ सार्गिणे नमः। ॐ वैकुण्ठमन्दिराय नमः। ॐ हयग्रीवाय नमः। ॐ कैटभारये नमः। ॐ ग्राहघ्नाय नमः। ॐ गजरक्षकाय नमः। ॐ सर्वसंशयविच्छेत्रे नमः। ॐ सर्वभक्तसमुत्सुकाय नमः। ॐ कपर्दिने नमः। ॐ कामहारिणे नमः। ॐ कलायै नमः। ॐ काष्ठायै नमः। ॐ स्मृतये नमः। ॐ धृतये नमः। ॐ अनादये नमः। ॐ अप्रमेयौजसे नमः। ॐ प्रधानाय नमः। ॐ सन्निरूपकाय नमः। ॐ निर्लेपाय नमः। ॐ निःस्पृहाय नमः। ॐ असङ्गाय नमः। ॐ निर्भयाय नमः। ॐ नीतिपारगाय नमः। ॐ निष्प्रेष्याय नमः। ॐ निष्क्रियाय नमः। ॐ शान्ताय नमः। ॐ निष्प्रपञ्चाय नमः। ॐ निधये नमः। ॐ नयाय नमः। ॐ कर्मिणे नमः। ॐ अकर्मिणे नमः। ॐ विकर्मिणे नमः। ॐ कर्मेत्सवे नमः। ॐ कर्मभावनाय नमः। ॐ कर्माङ्गाय नमः। ॐ कर्मविन्यासाय नमः। ॐ महाकर्मिणे नमः। ॐ महाव्रतिने नमः। ॐ कर्मभुजे नमः। ॐ कर्मफलदाय नमः। ॐ कर्मेशाय नमः। ॐ कर्मनिग्रहाय नमः। ॐ नराय नमः। ॐ नारायणाय नमः। ॐ दान्ताय नमः। ॐ कपिलाय नमः। ॐ कामदाय नमः। ॐ शुचये नमः। ॐ तप्त्रे नमः। ॐ जप्त्रे नमः। ॐ अक्षमालावते नमः। ॐ गन्त्रे नमः। ॐ नेत्रे नमः। ॐ लयाय नमः। ॐ गतये नमः। ॐ शिष्टाय नमः। ॐ द्रष्ट्रे नमः। ॐ रिपुद्वेष्ट्रे नमः। ॐ रोष्ट्रे नमः। ॐ वेष्ट्रे नमः। ॐ महानटाय नमः। ॐ रौद्रे नमः। ॐ गोद्रे नमः। ॐ महायोद्रे नमः। ॐ श्रद्धावते नमः। ॐ सत्यधिये नमः। ॐ शुभाय नमः। ॐ मन्त्रिणे नमः। ॐ मन्त्राय नमः। ॐ मन्त्रगम्याय नमः। ॐ मन्त्रकृते नमः। ॐ परमन्त्रहृते नमः। ॐ मन्त्रभृते नमः। ॐ मन्त्रफलदाय नमः। ॐ मन्त्रेशाय नमः। ॐ मन्त्रविग्रहाय नमः। ॐ मन्त्राङ्गाय नमः। ॐ मन्त्रविन्यासाय नमः। ॐ महामन्त्राय नमः। ॐ महाक्रमाय नमः। ॐ स्थिरधिये नमः। ॐ स्थिरविज्ञानाय नमः। ॐ स्थिरप्रज्ञाय नमः। ॐ स्थिरासनाय नमः। ॐ स्थिरयोगाय नमः। ॐ स्थिराधाराय नमः। ॐ स्थिरमार्गाय नमः। ॐ स्थिरागमाय नमः। ॐ निःश्रेयसाय नमः। ॐ निरीहाय नमः। ॐ अग्नये नमः। ॐ निरवद्याय नमः। ॐ निरञ्जनाय नमः। ॐ निर्वैर्याय नमः। ॐ निरहङ्काराय नमः। ॐ निर्दम्भाय नमः। ॐ निरसूयकाय नमः। ॐ अनन्ताय नमः। ॐ अनन्तबाहूरवे नमः। ॐ अनन्ताङ्घ्रये नमः। ॐ अनन्तदृशे नमः। ॐ अनन्तवक्त्राय नमः। ॐ अनन्ताङ्गाय नमः। ॐ अनन्तरूपाय नमः। ॐ अनन्तकृते नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ ऊर्ध्वमूर्ध्ने नमः। ॐ ऊर्ध्वशाखकाय नमः। ॐ ऊर्ध्वाय नमः। ॐ ऊर्ध्वार्धरक्षिणे नमः। ॐ ऊर्ध्वज्वालाय नमः। ॐ निराकुलाय नमः। ॐ बीजाय नमः। ॐ बीजप्रदाय नमः। ॐ नित्याय नमः। ॐ निदानाय नमः। ॐ निष्कृतये नमः। ॐ कृतिने नमः। ॐ महते नमः। ॐ अणीयसे नमः। ॐ गरिम्णे नमः। ॐ सुषमायै नमः। ॐ चित्रमालिकाय नमः। ॐ नभःस्पृशे नमः। ॐ नभसो ज्योतिषे नमः। ॐ नभस्वते नमः। ॐ निर्नभसे नमः। ॐ नभसे नमः। ॐ अभवे नमः। ॐ विभवे नमः। ॐ प्रभवे नमः। ॐ शम्भवे नमः। ॐ महीयसे नमः। ॐ भूर्भुवाकृतये नमः। ॐ महानन्दाय नमः। ॐ महासूराय नमः। ॐ महोरासये नमः। ॐ महोत्सवाय नमः। ॐ महाक्रोधाय नमः। ॐ महाज्वालाय नमः। ॐ महाशान्ताय नमः। ॐ महागुणाय नमः। ॐ सत्यव्रताय नमः। ॐ सत्यपराय नमः। ॐ सत्यसन्धाय नमः। ॐ सताङ्गतये नमः। ॐ सत्येशाय नमः। ॐ सत्यसङ्कल्पाय नमः। ॐ सत्यचारित्रलक्षणाय नमः। ॐ अन्तश्चराय नमः। ॐ अन्तरात्मने नमः। ॐ परमात्मने नमः। ॐ चिदात्मकाय नमः। ॐ रोचनाय नमः। ॐ रोचमानाय नमः। ॐ साक्षिणे नमः। ॐ सौरये नमः। ॐ जनार्दनाय नमः। ॐ मुकुन्दाय नमः। ॐ नन्दनिष्पन्दाय नमः। ॐ स्वर्णबिन्दवे नमः। ॐ पुरन्दराय नमः। ॐ अरिन्दमाय नमः। ॐ सुमन्दाय नमः। ॐ कुन्दमन्दारहासवते नमः। ॐ स्यन्दनारूढचण्डाङ्गाय नमः। ॐ आनन्दिने नमः। ॐ नन्दनन्दनाय नमः। ॐ अनसूयानन्दनाय नमः। ॐ अत्रिनेत्रानन्दाय नमः। ॐ सुनन्दवते नमः। ॐ शङ्खवते नमः। ॐ पङ्कजकराय नमः। ॐ कुङ्कुमाङ्काय नमः। ॐ जयाङ्कुशाय नमः। ॐ अम्भोजमकरन्दाढ्याय नमः। ॐ निष्पङ्काय नमः। ॐ अगरुपङ्किलाय नमः। ॐ इन्द्राय नमः। ॐ चन्द्ररथाय नमः। ॐ चन्द्राय नमः। ॐ अतिचन्द्राय नमः। ॐ चन्द्रभासकाय नमः। ॐ उपेन्द्राय नमः। ॐ इन्द्रराजाय नमः। ॐ वागीन्द्राय नमः। ॐ चन्द्रलोचनाय नमः। ॐ प्रतीचे नमः। ॐ पराचे नमः। ॐ परस्मै धाम्ने नमः। ॐ परमार्थाय नमः। ॐ परात्पराय नमः। ॐ अपारवाचे नमः। ॐ पारागामिने नमः। ॐ पारावाराय नमः। ॐ परावराय नमः। ॐ सहस्वते नमः। ॐ अर्धदात्रे नमः। ॐ सहनाय नमः। ॐ साहसिने नमः। ॐ जैने नमः। ॐ तेजस्विने नमः। ॐ वायुविशिखिने नमः। ॐ तपस्विने नमः। ॐ तापसोत्तमाय नमः। ॐ ऐश्वर्योद्भूतिकृते नमः। ॐ भूतये नमः। ॐ ऐश्वर्याङ्गकलापवते नमः। ॐ अम्भोधिसायिने नमः। ॐ भगवते नमः। ॐ सर्वज्ञाय नमः। ॐ सामपारगाय नमः। ॐ महायोगिने नमः। ॐ महाधीराय नमः। ॐ महाभोगिने नमः। ॐ महाप्रभवे नमः। ॐ महावीराय नमः। ॐ महातुष्टये नमः। ॐ महापुष्टये नमः। ॐ महागुणाय नमः। ॐ महादेवाय नमः। ॐ महाबाहवे नमः। ॐ महाधर्माय नमः। ॐ महेश्वराय नमः। ॐ समीपगाय नमः। ॐ दूरगामिने नमः। ॐ स्वर्गमार्गनिरर्गलाय नमः। ॐ नगाय नमः। ॐ नगधराय नमः। ॐ नागाय नमः। ॐ नागेशाय नमः। ॐ नागपालकाय नमः। ॐ हिरण्मयाय नमः। ॐ स्वर्णरेतसे नमः। ॐ हिरण्यार्चिषे नमः। ॐ हिरण्यदाय नमः। ॐ गुणगण्याय नमः। ॐ शरण्याय नमः। ॐ पुण्यकीर्तये नमः। ॐ पुराणगाय नमः। ॐ जन्यभृते नमः। ॐ जन्यसन्नद्धाय नमः। ॐ दिव्यपञ्चायुधाय नमः। ॐ वसिने नमः। ॐ दौर्जन्यभङ्गाय नमः। ॐ पर्जन्याय नमः। ॐ सौजन्यनिलयाय नमः। ॐ अलयाय नमः। ॐ जलन्धरान्तकाय नमः। ॐ भस्मदैत्यनाशिने नमः। ॐ महामनसे नमः। ॐ श्रेष्ठाय नमः। ॐ स्रविष्ठाय नमः। ॐ द्राघिष्ठाय नमः। ॐ गरिष्ठाय नमः। ॐ गरुडध्वजाय नमः। ॐ ज्येष्ठाय नमः। ॐ द्रढिष्ठाय नमः। ॐ वर्षिष्ठाय नमः। ॐ द्राघीयसे नमः। ॐ प्रणवाय नमः। ॐ फणिने नमः। ॐ सम्प्रदायकराय नमः। ॐ स्वामिने नमः। ॐ सुरेशाय नमः। ॐ माधवाय नमः। ॐ मधवे नमः। ॐ निर्निमेषाय नमः। ॐ विधये नमः। ॐ वेधसे नमः। ॐ बलवते नमः। ॐ जीवनाय नमः। ॐ बलिने नमः। ॐ स्मर्त्रे नमः। ॐ श्रोत्रे नमः। ॐ विकर्त्रे नमः। ॐ ध्यात्रे नमः। ॐ नेत्रे नमः। ॐ समाय नमः। ॐ असमाय नमः। ॐ होत्रे नमः। ॐ पोत्रे नमः। ॐ महावक्त्रे नमः। ॐ रन्त्रे नमः। ॐ मन्त्रे नमः। ॐ खलान्तकाय नमः। ॐ दात्रे नमः। ॐ ग्राहयित्रे नमः। ॐ मात्रे नमः। ॐ नियन्त्रे नमः। ॐ अनन्तवैभवाय नमः। ॐ गोप्त्रे नमः। ॐ गोपयित्रे नमः। ॐ हन्त्रे नमः। ॐ धर्मजागरित्रे नमः। ॐ धवाय नमः। ॐ कर्त्रे नमः। ॐ क्षेत्रकराय नमः। ॐ क्षेत्रप्रदाय नमः। ॐ क्षेत्रज्ञाय नमः। ॐ आत्मविदे नमः। ॐ क्षेत्रिणे नमः। ॐ क्षेत्रहराय नमः। ॐ क्षेत्रप्रियाय नमः। ॐ क्षेमकराय नमः। ॐ मरुते नमः। ॐ भक्तिप्रदाय नमः। ॐ मुक्तिदायिने नमः। ॐ शक्तिदाय नमः। ॐ युक्तिदायकाय नमः। ॐ शक्तियुजे नमः। ॐ मौक्तिकस्रग्विणे नमः। ॐ सूक्तये नमः। ॐ आम्नाय सूक्तिगाय नमः। ॐ धनञ्जयाय नमः। ॐ धनाध्यक्षाय नमः। ॐ धनिकाय नमः। ॐ धनदाधिपाय नमः। ॐ महाधनाय नमः। ॐ महामानिने नमः। ॐ दुर्योधनविमानिताय नमः। ॐ रत्नाकराय नमः। ॐ रत्नरोचिषे नमः। ॐ रत्नगर्भाश्रयाय नमः। ॐ सुजये नमः। ॐ रत्नसानुनिधये नमः। ॐ मौलिरत्नभासे नमः। ॐ रत्नकङ्कणाय नमः। ॐ अन्तर्लक्ष्याय नमः। ॐ अन्तरभ्यासिने नमः। ॐ अन्तर्ध्येयाय नमः। ॐ जितासनाय नमः। ॐ अन्तरङ्गाय नमः। ॐ दयावते नमः। ॐ अन्तर्मायाय नमः। ॐ महार्णवाय नमः। ॐ सरसाय नमः। ॐ सिद्धरसिकाय नमः। ॐ सिद्धये नमः। ॐ साध्याय नमः। ॐ सदागतये नमः। ॐ आयुःप्रदाय नमः। ॐ महायुष्मते नमः। ॐ अर्चिष्मते नमः। ॐ ओषधीपतये नमः। ॐ अष्टश्रियै नमः। ॐ अष्टभागाय नमः। ॐ अष्टककुद्रव्याप्तयशसे नमः। ॐ व्रतिने नमः। ॐ अष्टापदाय नमः। ॐ सुवर्णाभाय नमः। ॐ अष्टमूर्तये नमः। ॐ त्रिमूर्तिमते नमः। ॐ अस्वप्नाय नमः। ॐ स्वप्नगाय नमः। ॐ स्वप्नाय नमः। ॐ सुस्वप्नफलदायकाय नमः। ॐ दुःस्वप्नध्वंसकाय नमः। ॐ ध्वस्तदुर्निमित्ताय नमः। ॐ शिवङ्कराय नमः। ॐ सुवर्णवर्णाय नमः। ॐ सम्भाव्याय नमः। ॐ वर्णिताय नमः। ॐ वर्णसम्मुखाय नमः। ॐ सुवर्णमुखरीतीरशिवध्यातपदाम्बुजाय नमः। ॐ दाक्षायणी वचस्तुष्टाय नमः। ॐ दुर्वासो दृष्टिगोचराय नमः। ॐ अम्बरीषव्रतप्रीताय नमः। ॐ महाकृत्तिविभञ्जनाय नमः। ॐ महाभिचारकध्वंसिने नमः। ॐ कालसर्पभयान्तकाय नमः। ॐ सुदर्शनाय नमः। ॐ कालमेघश्यामलाय नमः। ॐ श्रीमन्त्रभाविताय नमः। ॐ हेमाम्बुजसरस्नायिने नमः। ॐ श्रीमनोभाविताकृतये नमः। ॐ श्रीप्रदत्ताम्बुजस्रग्विणे नमः। ॐ श्रीकेळये नमः। ॐ श्रीनिधये नमः। ॐ भवाय नमः। ॐ श्रीप्रदाय नमः। ॐ वामनाय नमः। ॐ लक्ष्मीनायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ सन्तृप्ताय नमः। ॐ तर्पिताय नमः। ॐ तीर्थस्नातृसौख्यप्रदर्शकाय नमः। ॐ अगस्त्यस्तुतिसंहृष्टाय नमः। ॐ दर्शिता व्यक्तभावनाय नमः। ॐ कपिलार्चिषे नमः। ॐ कपिलवते नमः। ॐ सुस्नाताघविपाटनाय नमः। ॐ वृषाकपये नमः। ॐ कपिस्वामि मनोन्तस्थितविग्रहाय नमः। ॐ वह्निप्रियाय नमः। ॐ अर्धसम्भाव्याय नमः। ॐ जनलोकविधायकाय नमः। ॐ वह्निप्रभाय नमः। ॐ वह्नितेजसे नमः। ॐ शुभाभीष्टप्रदाय नमः। ॐ यमिने नमः। ॐ वारुणक्षेत्रनिलयाय नमः। ॐ वरुणाय नमः। ॐ वारणार्चिताय नमः। ॐ वायुस्थानकृतावासाय नमः। ॐ वायुगाय नमः। ॐ वायुसम्भृताय नमः। ॐ यमान्तकाय नमः। ॐ अभिजननाय नमः। ॐ यमलोकनिवारणाय नमः। ॐ यमिनामग्रगण्याय नमः। ॐ संयमिने नमः। ॐ यमभाविताय नमः। ॐ इन्द्रोद्यानसमीपस्थाय नमः। ॐ इन्द्रदृग्विषयाय नमः। ॐ प्रभवे नमः। ॐ यक्षराट्सरसीवासाय नमः। ॐ अक्षय्यनिधिकोसकृते नमः। ॐ स्वामितीर्थकृतावासाय नमः। ॐ स्वामिध्येयाय नमः। ॐ अधोक्षजाय नमः। ॐ वराहाद्यष्टतीर्थाभिसेविताङ्घ्रिसरोरुहाय नमः। ॐ पाण्डुतीर्थाभिषिक्ताङ्गाय नमः। ॐ युधिष्ठिरवरप्रदाय नमः। ॐ भीमान्तःकरणारूढाय नमः। ॐ श्वेतवाहनसख्यवते नमः। ॐ नकुलाभयदाय नमः। ॐ माद्रीसहदेवाभिवन्दिताय नमः। ॐ कृष्णासपथसन्धात्रे नमः। ॐ कुन्तीस्तुतिरताय नमः। ॐ दमिने नमः। ॐ नारदादिमुनिस्तुत्याय नमः। ॐ नित्यकर्मपरायणाय नमः। ॐ दर्शिता व्यक्तरूपाय नमः। ॐ वीणानादप्रमोदिताय नमः। ॐ षट्कोटितीर्थचर्यावते नमः। ॐ देवतीर्थकृताश्रमाय नमः। ॐ बिल्वामलजलस्नायिने नमः। ॐ सरस्वत्यम्बुसेविताय नमः। ॐ तुम्बुरूदकसंस्पर्शजनचित्ततमोपहाय नमः। ॐ मत्स्यवामनकूर्मादितीर्थराजाय नमः। ॐ पुराणभृते नमः। ॐ चक्रध्येयपदाम्भोजाय नमः। ॐ शङ्खपूजितपादुकाय नमः। ॐ रामतीर्थविहारिणे नमः। ॐ बलभद्रप्रतिष्ठिताय नमः। ॐ जामदग्न्यसरस्तीर्थजलसेचनतर्पिताय नमः। ॐ पापापहारिकीलालसुस्नाताघविनाशनाय नमः। ॐ नभो गङ्गाभिषिक्ताय नमः। ॐ नागतीर्थाभिषेकवते नमः। ॐ कुमारधारातीर्थस्थाय नमः। ॐ वटुवेशाय नमः। ॐ सुमेखलाय नमः। ॐ वृद्धस्य सुकुमारत्वप्रदाय नमः। ॐ सौन्दर्यवते नमः। ॐ सुखिने नमः। ॐ प्रियंवदाय नमः। ॐ महाकुक्षये नमः। ॐ इक्ष्वाकुकुलनन्दनाय नमः। ॐ नीलगोक्षीरधाराभुवे नमः। ॐ वराहाचलनायकाय नमः। ॐ भरद्वाजप्रतिष्ठावते नमः। ॐ बृहस्पतिविभाविताय नमः। ॐ अञ्जनाकृतपूजावते नमः। ॐ आञ्जनेयकरार्चिताय नमः। ॐ अञ्जनाद्रिनिवासाय नमः। ॐ मुञ्जकेशाय नमः। ॐ पुरन्दराय नमः। ॐ किन्नरद्वन्द्वसम्बन्धिबन्धमोक्षप्रदायकाय नमः। ॐ वैखानसमाखारम्भाय नमः। ॐ वृषज्ञेयाय नमः। ॐ वृषाचलाय नमः। ॐ वृषकाय प्रभेत्रे नमः। ॐ क्रीडनादारसम्भ्रमाय नमः। ॐ सौवर्चलेयविन्यस्तराज्याय नमः। ॐ नारायणप्रियाय नमः। ॐ दुर्मेधोभञ्जकाय नमः। ॐ प्राज्ञाय नमः। ॐ ब्रह्मोत्सवमहोत्सुकाय नमः। ॐ भद्रासुरशिरश्छेत्रे नमः। ॐ भद्रक्षेत्रिणे नमः। ॐ सुभद्रवते नमः। ॐ मृगयाक्षीणसन्नाहाय नमः। ॐ शङ्खराजन्यतुष्टिदाय नमः। ॐ स्थाणुस्थाय नमः। ॐ वैनतेयाङ्गभाविताय नमः। ॐ अशरीरवते नमः। ॐ भोगीन्द्रभोगसंस्थानाय नमः। ॐ ब्रह्मादिगणसेविताय नमः। ॐ सहस्रार्कच्छटाभास्वद्विमानान्तस्थिताय नमः। ॐ गुणिने नमः। ॐ विश्वक्सेनकृतस्तोत्राय नमः। ॐ सनन्दनपरिवृताय नमः। ॐ जाह्नव्यादिनदीसेव्याय नमः। ॐ सुरेशाद्यभिवन्दिताय नमः। ॐ सुराङ्गना नृत्यपराय नमः। ॐ गन्धर्वोद्गायनप्रियाय नमः। ॐ राकेन्दुसङ्कासनखाय नमः। ॐ कोमलाङ्घ्रिसरोरुहाय नमः। ॐ कच्छपप्रपदाय नमः। ॐ कुन्दगुल्फकाय नमः। ॐ स्वच्छकूर्पराय नमः। ॐ मेदुरस्वर्णवस्त्राढ्यकटिदेशस्थमेखलाय नमः। ॐ प्रोलसच्छुरिका भास्वत्कटिदेशाय नमः। ॐ शुभङ्कराय नमः। ॐ अनन्तपद्मजस्थाननाभये नमः। ॐ मौक्तिकमालिकाय नमः। ॐ मन्दारचाम्पेयमालिने नमः। ॐ रत्नाभरणसम्भृताय नमः। ॐ लम्बयज्ञोपवीतिने नमः। ॐ चन्द्रश्रीखण्डलेपवते नमः। ॐ वरदाय नमः। ॐ अभयदाय नमः। ॐ चक्रिणे नमः। ॐ शङ्खिने नमः। ॐ कौस्तुभदीप्तिमते नमः। ॐ श्रीवत्साङ्कितवक्षस्काय नमः। ॐ लक्ष्मीसंसृतहृत्तटाय नमः। ॐ नीलोत्पलनिभाकाराय नमः। ॐ सोणाम्भोजसमाननाय नमः। ॐ कोटिमन्मथलावण्याय नमः। ॐ चन्द्रिकास्मितपूरिताय नमः। ॐ सुधा स्वच्छोर्ध्वपुण्ड्राय नमः। ॐ कस्तूरीतिलकाञ्चिताय नमः। ॐ पुण्डरीकेक्षणाय नमः। ॐ स्वच्छाय नमः। ॐ मौलिशोभाविराजिताय नमः। ॐ पद्मस्थाय नमः। ॐ पद्मनाभाय नमः। ॐ सोममण्डलगाय नमः। ॐ बुधाय नमः। ॐ वह्निमण्डलगाय नमः। ॐ सूर्याय नमः। ॐ सूर्यमण्डलसंस्थिताय नमः। ॐ श्रीपदये नमः। ॐ भूमिजानये नमः। ॐ विमलाद्यभिसंवृताय नमः। ॐ जगत्कुटुम्बजनित्रे नमः। ॐ रक्षकाय नमः। ॐ कामितप्रदाय नमः। ॐ अवस्थात्रययन्त्रे नमः। ॐ विश्वतेजस्वरूपवते नमः। ॐ व्यक्तये नमः। ॐ ज्ञेयाय नमः। ॐ ज्ञानगम्याय नमः। ॐ ज्ञानातीताय नमः। ॐ सुरातिगाय नमः। ॐ ब्रह्माण्डान्तर्बहिर्व्याप्ताय नमः। ॐ वेङ्कटाद्रिगदाधराय नमः। इति श्री ब्रह्माण्ड पुराणान्तर्गत श्री वेङ्कटेश सहस्रनामावली समाप्त। गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यम्। गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यम्। मनसि लसतु मम नित्यम्। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा गुरुदेव, मम पापमपा गुरुदेव। जलजनयन विधि नमुचिहरण मुख विबुध विनुत पद पद्मा। जलजनयन विधि नमुचिहरण मुख विबुध विनुत पद पद्मा। विबुध विनुत पद पद्मा। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा गुरुदेव, मम पापमपा गुरुदेव। भुजगशयन भव मदन जनक मम जनन मरण भयहारी। भुजगशयन भव मदन जनक मम जनन मरण भयहारी। जनन मरण भयहारी। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा गुरुदेव, मम पापमपा गुरुदेव। शङ्ख चक्रधर दुष्ट दैत्य हर सर्वलोक शरणा। शङ्ख चक्रधर दुष्ट दैत्य हर सर्वलोक शरणा। सर्वलोक शरणा। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा गुरुदेव, मम पापमपा गुरुदेव। अगणित गुणगण शरण शरणद विदलित सुररिपुजाल। अगणित गुणगण शरण शरणद विदलित सुररिपुजाल। विदलित सुररिपुजाल। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा गुरुदेव, मम पापमपा गुरुदेव। भक्तवर्यमिह भूरि करुणया पाहि भारती तीर्थम्। भक्तवर्यमिह भूरि करुणया पाहि भारती तीर्थम्। पाहि भारती तीर्थम्। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा गुरुदेव, मम पापमपा गुरुदेव। गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यम्। गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यम्। मनसि लसतु मम नित्यम्। मम तापमपा गुरुदेव, मम पापमपा गुरुदेव, मम तापमपा। पाकुरु देव मम पापमपाकुरु देव मम तापमपाकुरु देव मम पापमपाकुरु देव। కమలాకుచూచుక కుంకుమతో నియతారుణితాతుల నీలతనో కమలాయతలోచన లోకపతే విజయీ భవ వెంకటశైలపతే సచతుర్ముఖ షణ్ముఖ పంచముఖ ప్రముఖాఖిల దైవత మౌలిమణే शरणागत वत्सल सारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दोर्विषहैरनुवेलकृतैरपराधशतैः भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अधिवेङ्कटशैलमुदारमते जनताभिमताधिकदानरतात् परदेवतया गदितान्निगमै कमलादयितान्न परं कलये। वशगोपवधूशतकोटिवृतात् स्मरकोटिसमात् प्रतिवल्लविकाभिमतात् सुखदात् वसुदेवसुतान्न परं कलये। अभिरामगुणाकर दाशरथे जगदेकधनुर्धर धीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलधे। अवनीतनया कमनीयकरं रजनीकर चारुमुखाम्बुरुहम् रजनीचर राजतमो मिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघशरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्भोजयुग्मं प्रणामेच्छयागत्य सेवां करोमि। सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषान्न शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषान्न शेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। వెంకటేశ అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. రఘుకుల తిలక రఘురామచంద్ర సీతాపతే శ్రీరామచంద్ర. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. భూషణ యశోదనందన రాధాపతే గోపాలకృష్ణ. యదుకుల భూషణ యశోదనందన రాధాపతే గోపాలకృష్ణ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. భూషణ కైలాసవాస గౌరీపతే శివ శంభో శంకర. కుండలి భూషణ కైలాసవాస గౌరీపతే శివ శంభో శంకర. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. సాగరలంఘన శ్రీరామదూత అంజని పుత్ర శ్రీ ఆంజనేయ. సాగరలంఘన శ్రీరామదూత అంజని పుత్ర శ్రీ ఆంజనేయ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. శ్వేతాంబరధర శ్రీ చిద్విలాస షిరిడీపతే శ్రీ సాయినాథ. శ్వేతాంబరధర శ్రీ చిద్విలాస షిరిడీపతే శ్రీ సాయినాథ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. ఆదిశేష అనంత శయన శ్రీనివాస శ్రీ వెంకటేశ. కలియుగ దేవా కరుణించరావా మంగళ द्वारकापते श्री वेङ्कटेश कलियुगदेवा करुणिंचरावा मंगापते श्री वेङ्कटेश आदिशेष अनन्तशयन श्रीनिवास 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 श्री वेङ्कटेश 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 पाहि मां श्रीनिवास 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 रक्ष मां वेङ्कटेश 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 पाहि मां श्रीनिवास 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 रक्ष मां वेङ्कटेश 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 पाहि मां श्रीनिवास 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 रक्ष मां वेङ्कटेश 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 पाहि मां श्रीनिवास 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 रक्ष मां वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष मां वेङ्कटेश पाहि मां श्रीनिवास रक्ष मां श्रीनिवास पाहि मां वेङ्कटेश रक्ष मां अखिलांड कोटि ब्रह्मांड नायका आनंद निलय वर परिपालका గోవింద గోవింద పువ్వు పున్నమి వెన్నెల గోవింద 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 చిన్ని కుమాల సేవల గోవింద గోవింద వినా వెంకటేశం వెన్నెల గోవింద ననాథో ననాథ గోవింద సదా వెంకటేశం స్మరామి స్మరామి अखिलांड कोटि ब्रह्मांड नायका आनंद निलय वर परिपालका श्री वेंकटेश श्रित संबंधा सेवा भाग्यं देहि मुकुंदा కోటి బ్రహ్మాండ నాయక ఆనంద నిలయ వర పరిపాలక తిరుపదములకు తిరువడిదండలు శ్రీభూసతులకు సిరిహారములు తిరుపదములకు తిరువడిదండలు శ్రీభూసతులకు సిరిహారములు అకళంక శంఖ చక్రాలకు అపురూప కుసుమ మాలికలు అజానుబాహు పర్యంతము అలరుల తావళ హారములు అఖిలాండ కోటి బ్రహ్మాండ నాయకా ఆనంద నిలయ వర పరిపాలకా అఖిలాండ కోటి బ్రహ్మాండ నాయక ఆనంద నిలయ వర పరిపాలక మల్లె మరుమల్లె మధుర మందార మనోరంజితాలు చంపక పారిజాత చామంతి జాజి విరజాజి సంపెంగలు కలువలు కమలాలు కనకాంబరాలు పొన్న పొగడ మొల్ల మొగలి గులాబీలు మరువం దమనం మావి మాచి వట్టి వేరు కురువేరులు గరుడా గన్నేరు నందవనమాలి. తులసీ దళాలు. నీ కోసం విరిసే, నిన్ను చూసి మురిసే, నీ మేను తాకి మెరిసే. అఖిలాండ కోటి బ్రహ్మాండ నాయక, ఆనంద నిలయ వర పరిపాలక. కట్టెదుర వైకుంఠము కాణ చైన కొండ ఎట్టెలాయ మహిమలే తిరుమల.